नारायणीयं 50வது दशकं वत्सासुरवधं बकासुरवधम् तरलमधुकृतबृन्दे बृन्दावनेतमनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसको देव श्रीमन्विचेरितधारयन् गवलमुरलीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं बृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वाचकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विच्छायतोष विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितं तमत चरणे विभ्रामयन् मुहुरुच्चकैः कुहजनमहावृक्षे चिक्षेपितक्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतजनवक्षुण्ण चोणीरुहशतकानने दिवि बृन्दारका कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदाहरे सुरभिलतमामूर्धन् योद्वं कुतः कुसुमावली निपतति तवेद्युक्तो बालै सहेलमुदैरयः झटिति धनुजक्षेपणोद्वं गतस्तरुमण्डलात् कुसुमनिकरसोऽयं नूनं समेति शनैरितिः क्वचन दिवसे भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुभर्गं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिलनिगिलग्नग्निः प्रख्यं पुनर्धृतमुद्वमन् दलयितुमगात्रोट्या कोट्या तदा तु भवान् विभो कलजनभिदा चुञ्चुश्चञ्चु प्रगृह्य ददारतं सपति सहजां संद्रष्टुं वामृतां खलु पूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा समननिलयं याते तस्मिन् बके सुमनोगणे किरति सुमनो बृन्दं बृन्दावनात् गृहमय्यताः ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्याराद् आरूढमोदमुदीक्षितः जनितजननी नन्दानन्दः समीरणमन्दिर प्रतितवसते सौरे दूरीकुरुष्व ममामयान् गुरुवायूरप्पा शरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।